सर्वेभ्यः नमस्कारः। इदानीं संस्कृतक्रीडाः इदानीं प्रचलन्ति। क्रीडायां वयं मग्नाः भवामः। आगच्छन्तु। 6 गणेषु इदानीं क्रीडा चलति। वयम् एकत्र गत्वा योजयामः, ततः अग्रे अग्रे वयं गच्छामः। अत्र प्रथमं गच्छामः इति चिन्तयामि। शिरः, कर्णः, कण्ठः, नासिका, हस्तः, मुष्टिः, अंगुली, नखः, उदरं, जानुः, पादः, हस्तः, वामहस्तः, दक्षिणहस्तः, वामहस्तः अंगुली, दक्षिणहस्तः अंगुली, वेणी केशः। इदानीम् अस्मिन् गणे क्रीडा समाप्ता। अग्रिमगणे अपि तत्रापि समानक्रीडा एव इति चिन्तयामि। समानक्रीडा एव। महोदयः, कार्तिकेयन् महोदयः अत्र क्रीडां कारयन् अस्ति। केशः, पादः, नासिका, उदरं, कर्णः, शिरः, कपोलः, दन्तः, नेत्रं महोदय, गणस्य नाम? शिक्षागणः। क्रीडा इदानीम् अभवत्। अग्रे तत्र अन्यत् क्रीडा चलति। नवनीतचोरक्रीडा इति चिन्तयामि। नवनीतचोरक्रीडा अत्र चलति। अत्र वयम् अनन्तरम् आगच्छामः। नवनीतचोरक्रीडा अत्र कुत्रापि आरम्भतः इदानीं क्रीडन्ति। तद् क्रीडित्वा वयं तत्र गच्छामः इति चिन्तयामि। अग्रिमक्रीडायाः नाम अस्ति रामः, कृष्णः, बलरामः इति। एकः सर्वे मण्डलाकारेण दृष्टामः। एकः एवमेव भ्रमति। रामः इत्युक्ते एवमेव भवति। पुनः कृष्णः इत्युक्ते विपरीतदिशायां भ्रमति। बलरामः इत्युक्ते उपविशति। एवम् उपवेशम्। रामः पट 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 संस्कृतं। कृष्णः अस्माकं भाषा संस्कृतभाषा अस्माकं भाषा संस्कृत रामः भाषा संस्कृतभाषा अस्माकं भाषा संस्कृतभाषा कृष्णः वदतु संस्कृतं वदतु जल्दु जयतु संस्कृतभाषा। कृष्णः अस्माकं भाषा कृष्णः एव बहिः कृष्णः एव किल। अत्र अग्रिमक्रीडा अपि समाप्ता। अग्रे गच्छामः। सर्वेपि पादरक्षां धरन्ति इति कारणेन सोढुं तेषां शक्यते। मम न शक्यते एव। राम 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 कृष्ण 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 राम राम परशुराम। कृष्ण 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 राम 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 कृष्ण कृष्ण राम राम कृष्ण कृष्ण परशुराम। राम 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 कृष्ण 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 राम राम कृष्ण कृष्ण परशुराम। इदानीं क्रीडायाः नाम दर्पणक्रीडा। दर्पणः इत्युक्ते मिरर्। इदानीम् अहम् एतादृशं कर्तुं चेत् भवतः कथं करणीयम्? एतत् न जि, एतत् कर्तुं चेत् औट्। सेम् दर्पणः कथं रिफ्लेक्शन् अस्ति एतादृशं तदेव।
एतत् चेत् एतादृशं चेत् तदेव एतादृशं चेत् एतादृशं गच्छतु अस्तु तदेव क्रीडा कुर्मः वा आगच्छतु बृहत् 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 अस्तु भवती आगच्छतु बृहत् दर्पणः कथम् अस्तु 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 दर्पणः कथम् मात्रं न सम्यक् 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 अस्ति अभिनव अभिनव कृते सर्वे अन्तः आगच्छामः अन्तः नूतनं नूतनं किञ्चित् पृष्ठतः पृष्ठतः समीपे गत्वा करोतु एकस्य समीपे गत्वा करोतु अग्रे अग्रे एतादृशमेव तिरु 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 संस्कृत भाषा संस्कृत भाषा संस्कृत भाषा अन्यत्र पश्य सर्वत्र पश्य सर्वत्र पश्य बालकः वदति बालकः वदति संस्कृतेन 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 भाषणं कुरु भाषणं कुरु सम्भाषणं कुरु भाषणं अस्माकं च एषा भाषा युष्माकं च एषा भाषा अस्माकं च एषा भाषा अस्माकं च युष्माकं च अस्माकं च युष्माकं च सर्वेषां च एषा भाषा सर्वेषां च एषा भाषा आगच्छन्तु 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 आस्वादयन्तु आस्वादयन्तु